अस्मद्गुरुभ्यो नमः। अस्मद्गुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदांताचार्य ಇವತ್ತು ಪುಷ್ಪ ಪದ್ಧತಿ. ಪುಷ್ಪ ಪದ್ಧತಿಯಲ್ಲಿ 330ನೇ ಒಂದರಿಂದ ಜೊತೆನಲ್ಲಿ ಹೇಳೋಣ, ಆಮೇಲೆ ಮುಂದಕ್ಕೆ ಹೋಗೋಣ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದಕಾಭ್ಯಾಂ ನಮಃ. ಮ್ಯೂಟ್ ಮಾಡ್ಕೊಂಡು ಹೇಳ್ಬೋದು. अस्पृष्ट दोष परिमर्शमलङ्घमखिलं पुरुषार्थवर्गं चित्रं जनार्दन पदावनि साधकानां त्वयि अर्पिताः सुमनसः सहसा फलन्ति. ಪುಷ್ಪ ಪದ್ಧತಿನಲ್ಲಿ ಅದು 2 ಸಲ ಆಗಿದೆ. ಅಲ್ಲಿಂದ ಮುಂದಕ್ಕೆ ವಂದಾರುಭಿಸ್ಸುರಗಣೈಸ್ತ್ವಯಿ ಸಂಪ್ರಯುಕ್ತ ಮಾಲಾ ವಿಭಾತಿ ಮಧುಸೂದನ ಪಾದರಕ್ಷೀ ವಿಕ್ರಾಂತ ವಿಷ್ಣುಪದ ಸಂಶಯ ಬದ್ಧ ಸಖ್ಯ ಭಾಗೀರಥೀವ ಪರಿರಂಭಣ ಕಾಂಕ್ಷಿಣೀತೆ ಯೇ ನಾಮ ರಂಗ ನೃಪತೇರ್ಮಣಿಪಾದುಕೆ ತ್ವಾಂ अभ्यर्चयन्ति कमलैरधिकर्तृकामाः आरोपयत्यवहिता नियतिक्रमात्तान् कल्पान्तरीयकमलासनपत्रिकासु त्वय्यर्पितानि मनुजैर्मणिपादरक्षे दूर्वाङ्कुराणि सुलभान्यतमातुलस्यः साराधिकाः सपरिरङ्गनरेन्द्रशक्त्या संसारनागदमनौषधयो भवन्ति आराध्यनूनमसुरार्दनपादुके त्वाम् आमुष्मिकाय विभवाय सहस्रपत्तैः मन्वन्तरेषु परिवर्तिषु देवि मत्याः पर्यायतः परिणमन्ति सहस्रनेत्राः धन्यैस्त्वयि त्रिदशरक्षकपादरक्षे पुष्पाणि काञ्चनमयानि समर्पितानि विस्रंसिना विनमतो गिरिशोत्तमाङ्गात् आरग्वधेन मिलितान्यपृथक् भवन्ति विश्वोपसर्गशमनं त्वयि मन्यमानैः वैमानिकैः प्रणिहितं मणिपादरक्षे पद्मासहाय परपद्मनखार्चितस्ते नखार्चिष्यस्ते पुष्पोपहारविभवं पुनरुक्तयन्ति नाकौकसां शमयितुं परिपन्थिवर्गान् नाथे पदं त्वयि निवेशयितुं प्रवृत्ति त्वत्संश्रितां विजहतस्तुलसीं वमन्ति प्रस्थानकाहरवान् प्रथमद्विरेफाः रङ्गेशपादपरिभोगसुजातगन्धां सम्प्राप्य देवी भवतीं सह दिव्यपुष्पैः नित्योपदर्शितरसं न किलाद्रियन्ते नाभि सरोजमपि नन्दनचञ्चरीकाः रागेव काञ्चनपदावनि पुष्पवर्षात् संवर्तिते शमितदैत्यभयैः सुरेन्द्रैः पद्मे क्षणस्य पदपद्मनिमेषलाभे पुष्पाभिषेकमुचितं प्रतिपद्यसे त्वम् दिशि दिशि मुनिपत्न्यो दण्डकारण्यभागे न जहति बहुमानान् नूनमद्यापि मूलम् रघुपति पदरक्षे त्वत्परिष्कार हेतोः अपचित कुसुमानाम् अष्टमानोकहानाम् घटयसि परिपूर्णान् कृष्णमेघ प्रचारे कृतिभिरुपहृतैस्त्वं केतकी गर्भपत्रैः वरतनुपरिणामात् वामतः श्यामलानाम् प्रणति समय लग्नान् पादुके मौलिचन्द्रान्
परिचरणनियुक्तैः पादुके रङ्गभर्तुः पवनतनयमुख्यैरर्पितां त्वत्समीपे विनतविधिमुखेभ्यो निर्विशेषां द्विरेफाः कथमपि विभजन्ते काञ्चनीं पद्मपङ्क्तिम् विधिशिवपुरुहूतस्पर्शिकैर्दिव्यपुष्पैः त्वयि सह निपतन्तस्तत्तदुद्यानभृङ्गाः मधुरिपुवदरक्षे मञ्जुभिस्वैर्निनादैः अविदितपरमार्थान् नूनमध्यापयन्ति प्रशमयति जनानां संज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् अनुदिनमुपयातैरुत्थितं दिव्यपुष्पैः निगमपरिमलं ते निर्विशन् गन्धवाहः नाटिकां दर्शयिष्यन् अनिमिषतरुपुष्पैरर्चिते रङ्गमध्ये अभिनयमनुरूपं शिक्षयत्यात्मना त्वां प्रथमविहितलास्यः पादुके रङ्गनाथः अगलितनिजरागं देवि विष्णोः पदं तत् त्रिभुवनमहनीयां प्राप्य सन्ध्यामिव त्वां भवति विबुधमुक्तैः स्पष्टतारानुषङ्गाम् परिसरपतितैस्ते पारिजातप्रसूनैः व्यञ्जन्त्येते विभवमनघं रञ्जयन्त्यश्रुतीर्णः प्राध्वं रङ्गक्षितिपदिपदं पादुके धारयन्त्याः नादैरन्तर्निहितनिगमैर्नन्दनोद्यानभृङ्गाः दिव्यैः पुष्पैः स्नपितवपुषो देवि सौ स्नातिकास्ते किं पुष्पैः तुलसीदलैरभियुतं दूर्वापि दूरे स्थिता त्वत्पूजासमुकुन्दपादकृपया त्वं कामधेनुः सताम् प्रत्यग्राहृतदर्भपल्लवदलग्रासविलासोन्मुखी तेन स्तिष्ठतु सा वसिष्ठभवनद्वारोपकण्ठस्थले चूडारगध्वरजसा चूर्ण स्नपनं विधायते पूर्वं रङ्गेश पादुके त्वाम् अभिषिञ्चति मौलिगङ्गया शम्भुः इति पुष्पपद्धतिः श्रीरङ्गनाथ दिव्यमणिचरणारविन्दयोः समर्पयामि। श्रीरङ्गनाथ दिव्यमणिपादुकाभ्यां नमः। अथ त्रयोदश परागपद्धतिः श्रीरङ्गनाथ दिव्यमणिपादुकाभ्यां नमः। 351ರಿಂದ 1ಕ್ಕೆ ಎರಡನೇ ಸಲ ಹೇಳುವಂತ 2 ಲೈನ್ ಶ್ರವಣ. ಪಾಂತು ವಃ ಪದ್ಮನಾಭಸ್ಯ ಪಾದುಕಾ ಕೇಲಿಪಾಂಸವಃ ಅಹಲ್ಯಾ ದೇಹ ನಿರ್ಮಾಣ ಪರ್ಯಾಯ ಪರಮಾಣವಃ. पान्तु वः पद्मनाभस्य पादुका केलिपांसवः अहल्या देहनिर्माण पर्याय परमाणवः. ಹೇಳಮ್ಮಮ್ಮ. ಹೇಳಿ. ಪಾಂತು ವಃ ಪದ್ಮನಾಭಸ್ಯ ಪಾದುಕಾ ಕೇಲಿಪಾಂಸವಃ ಅಹಲ್ಯಾ ದೇಹ ನಿರ್ಮಾಣ ಪರ್ಯಾಯ ಪರಮಾಣವಃ. तव संचरणाद्रजो विभूतं यदिदं रङ्गनरेन्द्रपादरक्षे. तव संचरणाद्रजो विधूतं यदिदं रङ्गनरेन्द्रपादरक्षे. तव संचरणाद्रजतो विधूतं यदिदं रङ्गनरेन्द्रपादरक्षे. रजतो इव्या तव संचरणाद्रजो संचरणाद्रजो विधूतं पादरजः ಅಂದ್ರೆ पादधूळु अदमेतदनाविलानि कर्तुं कतकक्षोदैवाशु मानसानि. अलमे तदनाविलानि कर्तुं कतकक्षोदैवाशु मानसानि.
अलमेतदनाविलानि कर्तुं कद कदकक्षोद इवाशु मानसानि पुनरुक्त पितामहानुभावाः पुरुषाः केचिदपि पुनन्ति विश्वम् पुनरुक्तपितामहानुभावाः पुरुषाः केचिदमी पुनन्ति विश्वम् पुनरुक्तपितामहानुभावाः पुरुषाः केचिदमी पुनन्ति विश्वम् मधुवैरिपदारविन्दबन्धोः अपरागास्तव पादुके परागैः मधुवैरिपदारविन्दबन्धोः अपरागतस्तव पादुके परागैः मधुवैरिपदारविन्दबन्धोः अपरागाः तव पादुके परागैः अभियुक्तजनो निजार्भकाणां बहुशो रङ्गनरेन्द्रपादरक्षे अभियुक्तजनो निजार्भकाणाम् बहुशो रङ्गनरेन्द्रपादरक्षे अभियुक्तजनो निजार्भरकाणाम् बहुशो रङ्गनरेन्द्रपादरक्षे वनेपपिशाचमोचनार्थं रजसालिं पतितावकेन देहान् अवलेपपिशाचमोचनार्थम् रजसा लिम्पति तावकेन देहान् अवलेपपिशाचमोचनार्थम् रजसा लिम्पति तावकेन देहान् शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वर पादुके रजांसि शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वर पादुके रजांसि शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वर पादुके रजांसि विषमेषु बलेषु दानवानां व्यपनीतान्यशिरस्तमाविशन्ति विषमेषु बलेषु दानवानां शिरस्त्रमाविशन्ति विषमेषु बलेषु दानवानां व्यपनीतान्यशिरस्त्रमाविशन्ति कृतिनः शिरसा समुद्रमन्तः कतिचित् केशवपादुके रजस्त्री रुधिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते कृतिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते अयसस्तमसोऽपि दूरभूतम् परिपश्यन्ति विशुद्धमेव सत्त्वम् रजसस्तमसोऽपि धूरभूतम् परिपश्यन्ति विशुद्धमेव सत्त्वम् रजसस्तमसोऽपि दूरभूतम् परिपश्यन्ति विशुद्धमेव सत्त्वम् परिकम्परमश्चितोऽपि वेदाः प्रयतोरङ्गधुरीनपादरक्षे अधिकं पदमाश्रितोऽपि मेधाः प्रयतो रङ्गधुरीण पादरक्ष्ये अधिकं पदमाश्रितोऽपि वेदाः प्रयतो रङ्गधुरीण पादरक्षे अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव देवि नाभिजातः अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव देवि नाभिजातः अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव देवि नाभिजातः शुद्धः सत्त्ववपुषैव भवत्या पादुके विरजसौ हरिपादौ शुद्धसत्त्ववपुषैव भवत्या पादुके विरजसौ हरिपादौ शुद्धसत्त्ववपुषैव भवत्या पादुके विरजसौ हरिपादौ अस्तु किं पुनरिदं रजसा ते शुद्धसत्त्वमयतामनुजानाम् अस्तु किं पुनरिदं रजसा ते शुद्धसत्त्वमयतामनुजानाम्
अस्तु किं पुनरिदं रजसा ते शुद्धसत्त्वमयता मनुजानाम् तद्रजस्तमतनोति पादुके मानसान्यकठिनानि देहिनाम् तद्रजस्तव तनोति पादुके मानसान्यकठिनानि देहिनाम् तद्रजस्तव तनोति पादुके मानसान्यकठिनानि देहिनाम् स्तरस्य पदवी गतस्य यत् याचकारमुनिधर्मधारताम् प्रस्तरस्य पदवी गतस्य यत् याचकारमुनिधर्मधारताम् प्रस्तरस्य पदवी गतस्य यत् व्याचकारमुनिधर्मधारताम् अङ्गेशयस्य पुरुषस्य जगद्विभूत्यै तत्या परिक्रमविधौ मणिपादरक्षे रङ्गेशयस्य पुरुषस्य जगद्विभूत्यै रथ्या परिक्रमविधौ मणिपादरक्षे रङ्गेश यस्य पुरुषस्य जगद्विभूत्यै रथ्या परिक्रमविधौ मणिपादरक्षे सीमन्तदेशमनवद्य सरस्वतीनां सिन्धूरयन्ति भवती चरिताः परागाः सीमन्तदेशमनवध्य सरस्वतीनाम् सिन्धूरयन्ति भवती चरिताः परागाः सीमन्तदेशमनवद्य सरस्वतीनां सिन्धूरयन्ति भवति चरिताः परागाः ಇಲ್ಲಿಂದ ಮುಂದಕ್ಕೆ ಮೊದಲು ಹೊಸದಾಗಿ ಪಾಠ ಅದರಿಂದ ಅರ್ಧ ಸೆಂಟೆನ್ಸ್ ಹೇಳೋಣ ಮಾನ್ಯೇನ ರಂಗನೃಪತೆ ಮಣಿಪಾದ ರಕ್ಷೆ मान्येन रङ्गनृपथे मणिपादरक्ष्ये मान्येन रङ्गनृपतेर्मणिपादरक्षे ರೂಢಪದಾನಿ ರಜಸಾ ತವ ಭೂಷಯಂತಃ गूढापदानि रजसा तव भूषयन्तः गूढापदानि रजसा तव भूषयन्तः ಕಾಲಕ್ರಮೇಣ ಭಜತಾಂ ಕಮಲಾಸನಸ್ತ್ವಂ ಕಮಲಾಸನತ್ವಂ कालक्रमेण भजतां कमलासनत्वम् कालक्रमेण भजतां कमलासनत्वम् नाभी सरोजरजसां निवसन्ति मध्ये नाभिसरोजरजसां निवसन्ति मध्ये नाभिसरोजरजसां निवसन्ति मध्ये मातर्मुकुन्दचरणावनितावकीनाः माधर्मुकुन्दचरणावनितावकीनाः मातर्मुकुन्दचरणावनितावकीनाः चिन्तावशीकरणचूर्णविशेषकल्पाः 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 सञ्चारपांसुकणिकाः शिरसा वहन्तः सञ्चारपांसुकणिकाः शिरसा वहन्तः सञ्चारपांसुकणिकाः शिरसा वहन्तः विश्वं पुनन्ति पदपद्मपरागलेशैः विश्वं पुनन्ति पदपद्मपरागलेशैः विश्वं पुनन्ति पदपद्मपरागलेशैः आयोजितान्यमरधीभिरनन्यलभ्ये आयोजितान्यमलधीभिरनन्यलभ्ये आयोजितान्यमलधीभिरनन्यलभ्ये पादावनिष्टुतिवधूपटवासकृत्यै पादावनी श्रुतिवधूपटवासकृत्ये पादावनिश्रुतिवधूपटवासकृत्ये त्वत्सञ्चरप्रचलितानि रजांसि शौरेः तत्सञ्चरप्रचलितानि रजांसि शौरेः त्वत्सञ्चरप्रचलितानि रजांसि शौरेः प्रख्यापयन्ति पदपद्मपरागशोभाम्
प्रख्यापयन्ति पदपद्मपरागशोभाम् प्रख्यापयन्ति पदपद्मपरागशोभाम् मूर्धानमम्बमुरभिन्मणिपादरक्षे मूर्धानमम्भमुरभिन्मणिपादरक्ष्ये मूर्धानमम्बमुरभिन्मणिपादरक्षे येषां कदापि रजसा भवति पुनाति येषां कदापि रजसा भवति पुनाति येषां कदापि रजसा भवति पुनाति त्वामेव ते सुकृतिनः स्नपयन्ति काले त्वामेव ते सुकृतिनः स्नपयन्ति काले त्वामेव ते सुकृतिरस्नपयन्ति काले मन्दारदामरजसा मकुटच्युतेन मन्दारदामरजसा मकुटच्युतेन मन्दारदामरजसा मकुटच्युतेन प्रत्याविहाररजसा परिधूसरागी रत्या विहाररजसा परिधूसराङ्गीम् रथ्याभिहाररजसा परिधूसराङ्गीम् रङ्गेश्वरस्य ललितेषु महोत्सवेषु रङ्गेश्वरस्य ललितेषु महोत्सवेषु रङ्गेश्वरस्य ललितेषु महोत्सवेषु प्रस्फोटयत्यवनतो मणिपादरक्षे प्रस्फोटयत्यवनतो मणिपादुके त्वाम् स्फोटयत्यवनतो मणिपादुके त्वाम् गौरीपति स्वयमिभाजिन पल्लवेन गौरीपथिः स्वयमिभाजिन पल्लवेन गौरीपतिः स्वयमिभाजिन पल्लवेन नेदीयसां निजपरागनिवेशपूर्वम् नेदीयसां निजपरागनिवेशपूर्वम् नेदीयसां निजपरागनिवेशपूर्वम् स्पृष्ट्वा शिरंसि भवती भवरोगभाजाम् दृष्ट्वा शिरांसि भवति भवरोगभाजाम् स्पृष्ट्वा शिरांसि भवति भवरोगभाजाम् गाढं निपीड्य गरुडध्वजपादरक्षे गाढं निपीड्य गरुडध्वजपादरक्षे गाढं निवेद्य गरुडध्वजपादरक्षे मानग्रहं शमयतीव परैरसाध्यम् मानग्रहं शमयतीव परैरसाध्यम् मानग्रहं शमयतेव परैरसाध्यम् आपादपल्लवदनो अकुमारयूनः आपातपल्लवतनो अकुमारयूनः आपातपल्लवतनो अकुमारयूनः आदावनि प्रविशतो यमुनानि कुञ्जान् आदावनि प्रविशतो यमुनानि कुञ्जान् पादावनि प्रविशतो यमुनानि कुञ्जान् आसीदनङ्गसमरात् पुरतः प्रवृत्तः आसीदनङ्गसमरात् पुरुतः प्रवृत्तः आसीदनङ्गसमरात् पुरतः प्रवृत्तः तेनापरागैव ते पदवीं परागः तेनापराग इव ते पदवी परागः सेनापराग इव ते पदवीपरागः गङ्गापगातटलता गृहमाश्रयन्त्याः गङ्गापगातटलता गृहमाश्रयन्त्याः गङ्गापगा तटलता गृहमाश्रयन्त्याः पादावनि प्रचलितं पदवीरजस्ते पादावनि प्रचलितं पदवीरजस्ते पादावनि प्रचलितं पदवीरजस्ते
प्रायेण पावनतमं प्रणतस्य शम्भोः प्रायेण पावनतमं प्रणतस्य शम्भोः प्रायेण पावनतमं प्रणतस्य शम्भोः उद्धूलनं किमपि नूतनमातनोति उद्धूलनं किमपि नूतनमातनोति उद्धूलनं किमपि नूतनमातनोति 368 361 ಶುರು ಮಾಡಿದ್ದೀವಿ. ಇನ್ನು ಈ ಪರಾಗ ಪದ್ಧತಿ ಮುಗಿಸೋದಕ್ಕೆ ಅದು 380 ಮುಗಿಯುತ್ತೆ. ಇವತ್ತು ಇದನ್ನ ಪೂರ ಹೇಳೋಣ. ಒಂದು ಅರ್ಧ ಸೆಂಟೆನ್ಸ್ ಹೇಳಿದ್ದಲ್ಲ ಅದನ್ನೇ 369 ಅಂತೆ ತದಾ ತ್ವಮವಿಲಂಬಿತಮಾನಯಂತಿ अन्ते तदा त्वमविलम्बतमानयन्ति अन्ते तदा त्वमविलम्बितमानयन्ति ಅವಿಲಂಬಿತಮಾನಯಂತಿ ಜಗನ್ನಾಥ ಭುಜಂಗಶಯನಂ ಮಣಿಪಾದರಕ್ಷೇ रङ्गाद्भुजङ्गशयनं मणिपादरक्ष्ये रङ्गात् भुजङ्गशयनं मणिपादरक्षे ಹಿಂದೆ ಒಂದ್ಸಲಿ ಇದೆ ಬಂದಿತ್ತು ಮಮ ಅಂತಿಮ ಪ್ರಯಾಣೆ ನನ್ನ ಕಡೆಗಾಲದಲ್ಲಿ ಅಂತ. ಇಲ್ಲಿ ಕೂಡ ಹೇಳ್ತಾ ಇರೋದು ಹೇ ರತ್ನಪಾದಕ್ಕೆ ನನ್ನ ಅವಸಾನ ಕಾಲದಲ್ಲಿ ನೀನು ತಡ ಮಾಡದೆ ಶ್ರೀರಂಗ ವಿಮಾನದಿಂದ ಶೇಷಶಾಹಿಯನ್ನ ಅಂದರೆ ರಂಗನಾಥನ ಕರೆದು ತರುವವಳಾಗಿ ಕುಡಿ ರಾಶಿಯಿಂದ ಹೇಗೋ ಹಾಗೆ ನಿನ್ನ ಧೂಳಿಗಳಿಂದ ನನ್ನ ತಾಪವನ್ನು ಹೋಗಲಾಡಿಸ್ಬೇಕು. ಅಂತ್ಯಕಾಲದಲ್ಲಿ ಬಹಳ ತೀವ್ರವಾಗಿರುತ್ತೆ ಅವರವರ ಕರ್ಮದ ಪ್ರಕಾರ. ಪುಣ್ಯಶಾಲಿಗಳಾದವರು ಹರಿದ ಬಟ್ಟೆ ಬಿಟ್ಟಂಗೆ ಉಡ್ತಾರೆ, ಜೀರ್ಣಮಿವ ವಸ್ತ್ರಂ ಅಂತ. ಮಿಕ್ಕವರಿಗೆಲ್ಲ ಇದೆಲ್ಲ ಇದನ್ನೇ ನಾವೆಲ್ಲ ಸುತ್ತಮುತ್ತ ನೋಡೋದು. ಅದು ಬರೀ ಈ ಜನ್ಮದ ಕರ್ಮ ಅಂತಲ್ಲ, ಕರ್ಮಾಂತರದಿಂದ ಒಂದ್ ವೇಳೆ ಪ್ರಪತ್ತಿ ಇದೆಲ್ಲ ಮಾಡಿಸ್ಕೊಂಡಿದ್ದಾರೆ, ಅವೆಲ್ಲವನ್ನು ಇಲ್ಲೇ ಮುಗಿಸ್ಬೇಕು ಅಂದ್ರೆ ಅವರಿಗೆ ಎಲ್ಲ ಬ್ಯಾಲೆನ್ಸ್ ಮೀಲ್ ಅಂತ ಮಾಡಿ ಆಮೇಲೆ ಕರ್ಕೊಳ್ಳುವಂತ. ಸೊ ಅಂತ್ಯಕಾಲದ ಬಗ್ಗೆ ಹೇಳುವಂತದ್ದಕ್ಕೆ ಈ ಶ್ಲೋಕ ಬಂದಿದ್ದೀವಿ. ಅಂತೆ ತದಾ ತ್ವಂ ಅವಿಲಂಬಿತ ಮಾನಯಂತಿ ರಂಗಾದ್ ಭುಜಂಗಶೇರಂ ಮಣಿಪಾದರಕ್ಷೆ ಕಾಮಂ ನಿವರ್ತಯಿತುಮರ್ಹಸಿ ಸಂಜ್ವರಂ ಮೇ कामं निवर्तयितुमर्हसि संज्वरं मे कामं निवर्तयितुमर्हसि संज्वरं मे कर्पूरचूर्णपटलैरिव धूलिभिस्ते कर्पूरचूर्णपटलैरिव धूलिभिस्ते कर्पूरचूर्णपटलैरिव धूलिभिस्ते रङ्गेशपादसह धर्मचरित्वदीयान् रङ्गेशपादसह धर्मचरित्वदीयान् रङ्गेशपादसह धर्मचरित्वदीयान् मौलौ निवेश्य महितान् पदवीपरागान् मौलौ निवेश्य महितान् पदवीपरागान् मौलौ निवेश्य महितान् पदवीपरागान् सन्तस्त्रिवर्गपदवीमतिलङ्घयन्तः सन्धस्त्रिवर्गपदवीम् अतिलङ्घयन्तः सन्तस्त्रिवर्गपदवीम् अतिलङ्घयन्तः मौलौ पदं विदधते विबुधेश्वराणाम् मौलौ पदं विदधते विबुधेश्वराणाम् मौलौ पदं विदधते विबुधेश्वराणाम् मातस्तदा राघवपादरक्षे मातस्तथा राघवपादरक्ष्ये मातस्तदा राघवपादरक्षे त्वयि प्रसक्तं त्वरयोपयान्त्याम् त्वयि प्रसक्तं त्वरयोपयान्त्याम् त्वयि प्रसक्तं त्वरयोपयान्त्याम् रामृषेयं पदवीपरागम् परामृषेयं पदवीपरागम् परामृषेयं पदवीपरागम् प्राणैः प्रयाणाय समुज्जिहानैः प्राणैः प्रयाणाय समुज्जिहानैः प्राणैः प्रयाणाय समुज्जिहानैः तथागता राघवपादरक्षे
तथागत राघवपादरक्ष्ये तथागत राघवपादरक्षे सम्पश्यमानेषु तपोधनेषु सम्पश्यमानेषु तपोधनेषु सम्पश्यमानेषु तपोधनेषु आसीदहन्या तव पांसुलेशैः आसीदहल्या तव पांसुलेशैः आसीदहल्या तव पांसुलेशैः अपांसुलानां स्वयमग्रगण्या अपांसुलानां स्वयमग्रगण्या अपांसुलानां स्वयमग्रगण्या पश्यामि पद्मे क्षणपादरक्षे पश्यामि पद्मे क्षणपादरक्ष्ये पश्यामि पद्मे क्षणपादरक्षे भवां बुधिं पातुमिव प्रवृत्तान् भवाम्बुधिं पातुमिव प्रवृत्तान् भवाम्बुधिं पातुमिव प्रवृत्तान् भक्तोपयानत्वरया भवत्याः भक्तोपयानत्वरया भवत्याः भक्तोपज्ञानत्वरया भवत्याः पर्यस्यमानान् पदवीपरागान् पर्यस्यमानान् पदवीपरागान् पर्यस्यमानान् पदवीपरागान् पञ्चायुधे भूषणमेव शौरेः पञ्चायुधी भूषणमेव शौरेः पञ्चायुधे भूषणमेव शौरेः ततस्तवैतये मणिपादरक्षे यतस्तवैते मणिपादरक्ष्ये यतस्तवैते मणिपादरक्षे वितन्वते व्याप्तदिशः परागाः वितन्वते व्याप्तदिशः परागाः वितन्वते व्याप्तदिशः परागाः अन्तोदयान् शत्रचमूपरागान् शान्तोदयान् शत्रुचमूपरागान् शान्तोदयान् शत्रुचमूपरागान् परिणतिमकठोरां प्राप्तया यत्प्रभावात् परिणतिमकठोरां प्राप्तया यत्प्रभावात् परिणतिमकठोरां प्राप्तया यत्प्रभावात् अलभतशिलया स्वान् गौतमो धर्मदारान् ಎಷ್ಟಿದೆ 300 ಪೇಜ್ ಹಿಂದಕ್ಕೂ ಹೋಯ್ತು ಪುನರುಪಜನಿ ಶಂಖ ಅದೇನಾ ಅಲಭತ ಶಿಲಯಾ ಸ್ವಾನ್ ಗೌತಮೋ ಧರ್ಮದಾರಾನ್ अलभत शिलया स्वान् गौतमो धर्मदारान् पुनरुपजनि शङ्कावारकं पादुके तत् पुनरुपजनि शंखा वारकं पादुके तत् पुनरुपजनि शङ्खावारकं पादुके तत् प्रशमयति रजस्ते रागयोगं प्रजानाम् प्रशमयति रजस्ते रागयोगं प्रजानाम् प्रशमयति रजस्ते रागयोगं प्रजानाम् रजनिनिगमकाले रामगाथां पठन्तः रजनिनिगमकाले रामगाथां पठन्तः रजनिविगमकाले रामगाथां पठन्तः कुशिकतनयमुख्याः पादुके भावयन्ते कुशिकतनयमुख्या पादुके भावयन्ते कुशिकतनयमुख्याः पादुके भावयन्ते उपलशकलसक्तैस्तत्परागैरकाण्डे उपलशकलसक्तै त्वत्परागैरकाण्डे उपलशकलसक्तै त्वत्परागैरकाण्डे कुले उपलशकलसक्तैः तत्परागैः सक्तैः तत्परागैः ಸೇರಿದಾಗೇನಾಗುತ್ತೆ उपलशकलसक्तैस्तत्ಪರ ಸಾಕ್ತಾ ಬಂತು
सक्तैस्तत्परागैरकाण्डे सक्तैस्तत्परागैरकाण्डे हाँ विसर्ग हो गए स्था ताके सावत सांतावत वर्ग जनित मुनि कलत्रान दंडकारण्य भागान जनितमुनिकलत्रान् दण्डकारण्यभागान् जनितमुनिकळत्रान् दण्डकारण्यभागान् शुभसरणिरजो विशोभयन्ती धरित्री शुभसरणिरजोभिः शोभयन्ती धरित्रीम् शुभसरणिरजोभिः शोभयन्ते धरित्रीम् परिणतिरमणीयान् प्रक्षरन्ति कृमत्थान् परिणतिरमणीयान् प्रक्षरन्ती पुमर्थान् परिणतिरमणीयान् प्रक्षरन्ते पुमर्थान् भवति भुवनवन्द्या पादुके रङ्गभर्तुः भवति भुवनवन्द्या पादुके रङ्गभर्तुः भवति भुवनवन्द्या पादुके रङ्गभर्तुः शरणमुपगतानां शाश्वती कामधेनुः शरणमुपगतानां शाश्वती कामधेनुः शरणमुपगतानां शाश्वते कामधेनुः वनतरलितस्ते पादुके रङ्गभर्तुः पवनतरलितस्ते पादुके रङ्गभर्तुः पवनतरलितस्ते पादुके रङ्गभर्तुः विहरणसमयेषु व्याप्तविश्वः परागः विहरणसमयेषु व्याप्तविश्वत्परागः विहरणसमयेषु व्याप्तविश्वः परागः विषमविषयवर्त्मं व्याकुलानामजस्रम् विषमविषय विषमविषयवर्त्मन् व्याकुलानाम् अजस्रम् विषमविषयवर्त्मं व्याकुलानाम् अजस्रम् विषयवर्त्म वर्त्मम् ಇದೆಯಾ ಇಲ್ಲ ಇಲ್ಲ ಮಗ. विषमविषयवर्त्म वर्त्म व्याकुलानामजस्रम् व्यपनयति जनानां वासना रेणुजालम् व्यपनयति जनानां वासना रेणुजालम् व्यपनयति जनानां वासनारेणुजालम् निष्प्रत्यूह निष्प्रत्यूह निष्प्रत्यूहमुपासिषीमहि मुहुर्निःशेषदोषच्छिदः निष्प्रत्यूहमुपासिषीमहीमुहुः निश्चेषदोषच्छिदः मुहुर्निश्य अर्कावतारि मुहुर् मुहुर्निःशेषदोषच्छिदः मुहुर्निश्शेषदोषच्छिदः ಸಂಧಿ ಆದ್ರೆ निष्प्रत्यूहमुपासिषीमहि मुहुर्निःशेषदोषच्छिदः नित्यं रङ्गधुरन्धरस्य निगमस्तोमार्चिते पादुके नित्यं रङ्गधुरन्धरस्य निगमस्तोमार्चिते पादुके नित्यं रङ्गधुरन्धरस्य निगमस्तोमार्चिते पादुके धत्ते मूर्धविरादिपद्मि पद्मजनिता तत्तादृशी सन्ततिः धत्ते मूर्धभिरादिपद्मजनिता तत्तादृशी सन्ततिः धत्ते मूर्धविरादिपद्मजनिता तत्तादृशी सन्ततिः यत्सञ्चारपवित्रितक्षितिरजः पङ्क्तिः चतुःपञ्चशैः यत्सञ्चारपवित्रितक्षितिरजः पङ्क्तिं चतुःपञ्चशैः यत्सञ्चारपवित्रिते क्षितिरजः पङ्क्तिं चतुःपञ्चशैः वित्रितक्षितं क्षितिरजः रजसा परो रजस्तन्न खलु न लङ्घ्यते भगवतोऽपि पदम् रजसा परो रजस्तन्न खलु न लङ्घ्यते भगवतोऽपि पदम् रजसा परो रजस्तन्न खलु न लङ्घेत भगवतोऽपि पदम्
किमुत हृदयं मदीयं भवति यदि नाम पादुके न स्यात् किमुतहृदयं मदीयं भवति यदि नाम पादुके न स्यात् किमुत हृदयं मदीयं भवति यदि नाम पादुके न स्यात् इति परागपद्धति श्रीरङ्गनाथ दिव्यचरणारविन्दो समर्पयामि श्रीरङ्गनाथ दिव्यानि पादुकाभ्यां नमः अथ चतुर्दश नादपद्धतिः श्रीरङ्गनाथ दिव्यानि पादुकाभ्यां नमः श्रुतीनां भूषणानां ते शङ्खे रङ्गेन्द्रपादुके कृतीनां भूषणानां ते शङ्खे रङ्गेन्द्रपादुके श्रुतीनां भूषणानां ते शङ्खे रङ्गेन्द्रपादुके युतः सङ्घर्ष्य सञ्जातं रजः किमपि शिञ्जितम् मिथः सङ्घर्ष्य सञ्जातं रजः किमपि सिञ्चितम् विदः सङ्घर्ष सञ्जातं रजः किमपि सिञ्चितम् मुरभिन्मणिपादुके भवत्याः स्मुरभिन्मणिपादुके भवत्याः मुरभिन्मणिपादुके भवत्याः स्तुतिमाकर्णयतां मया निबद्धा श्रुतिमाकर्णयतां मया निबद्धाम् स्तुतिमाकर्णयता मया निबद्धाम् अवधीरयसीव मञ्जुनादैः अवधीरयसीव मञ्जुनादैः अवधेरयसेव मञ्जुनादैः अचमत्कारवचंसि दुर्जनानाम् अचमत्कारवचांसि दुर्जनानाम् अचमत्कारवचांसि दुर्जनानाम् विहितेष्वभिवादनेषु वेदैः विहितेष्वभिवादनेषु वेदैः विहितेष्वभिवादनेषु वेदैः कमनोदीरितरत्नगर्भनादा गमनोदीरितरत्नगर्भनाद गमनोदीरितरत्नगर्भनाद मधुरं मधुवैरिपादरक्षे मधुरं मधुवैरिपादरक्ष्ये मधुरं मधुवैरिपादरक्षे भवती प्रत्यभिवादनं विधत्ते भवति प्रत्यभिवादनं विधत्ते भवते प्रत्यभिवादनं विधत्ते वदते किमिहैव रङ्गनाथः स्वदते किमिहैव रङ्गनाथः स्वदते किमिहैव रङ्गनाथः मयि तिष्ठन् यदि वा परस्मिन् मयि तिष्ठन् यदि वा परस्मिन् पदे ಇದೆಯಲ್ಲ ಮಮ್ಮ मयि तिष्ठन् ಮೈ ತಿಷ್ಟನ್ ಯದಿ ವಾ ಪದೇ ಪರಸ್ಮಿನ್ ಅಂತಿದೆ पद इद्या ಹೌದು ಮಮ್ಮ ಇಲ್ವಲ್ಲ मयि तिष्ठन् यदि वा परस्मिन् हा ಈ ನನ್ನ ಹತ್ರ ಇರೋ ಬುಕ್ ಅಲ್ಲಿ ಇದೆ ಪದೇ ಪರಸ್ಮಿನ್ ಇದೆ ಯದಿ ವಾ ಪದೇ ಪರಸ್ಮಿನ್ ಅಂತಿದೆ पदो ಬೇಡ यदि वा ಪದೇ परस्मिन् ತೆಗೆದ್ಬಿಡ್ಲಾ हा ತೆಗೆದ್ಬಿಡು ಓಕೆ ಮಮ್ಮ ಮೈ ತಿಷ್ಟನ್ ಯದಿ ವಾ ಪರಸ್ಮಿನ್ ಹೆಸರು ಹಾಕೊಂಡಿಕನ್ನ ಪಾದುಕಾ ಸಹಸ್ರ ಹಾಕೊಂಡಿರ್ಕನ್ನ ಪಾದುಕಾ ಸಹಸ್ರಂ वांगो स्वदते किमिहैव रङ्गनाथः मयि तिष्ठन् यदि वा पदे परस्मिन् इदः ದೇವಿ ರತ್ನ ಪಾದುಕಿಯೇ ಇಲ್ಲಿಯೇ ನನ್ನ ಮೇಲೆ ನಿಂತಿರುವ ರಂಗನಾಥ ನಿಮಗೆ ಪ್ರಿಯನೋ ಅಥವಾ ಪರಮ ಪದದಲ್ಲಿರೋನು ಯದಿವ ಪರಸ್ಮಿನ್ ಅಂದ್ರೆ ಪರಮ ಪದದಲ್ಲಿ ಎಂದು ಇತಿ ಪೃಚ್ಛಸಿ ದೇವಿ ನಮಸ್ಕಾರ ಮಧುರೈಸ್ತ್ವಂ ಮಣಿಪಾದುಕೆ ನಿನಾದೈತಿ ಮಧುರವಾದ ನಿನ್ನ ನಿನಾದಗಳಿಂದ ನಮ್ಮನ್ನು ನೀನು ಕೇಳ್ತಾ ಇರುವಂತೆ ಇದು ನಿಶ್ಚಯ. ಇದು ನಾದ ಪದ್ಧತಿ. ಪಾದುಕೆನಲ್ಲಿ ನಾದ ಉಂಟಾಗೋದು ಅದನ್ನ ಹೇಳ್ತಾ ಇದ್ದಾರೆ. ಯದಿವ ಪರಸ್ಮಿನ್ ಪದೇ ಪರಸ್ಮಿನ್ ಇದು ಪಾಠಾಂತರ ಅಷ್ಟೇ, ಅದಕ್ಕೊಂದು ಬ್ರಾಕೆಟ್ ಹಾಕಬಹುದು. ಅಲ್ಲಿ ಅರ್ಥ ಏನ್ ವ್ಯತ್ಯಾಸ ಆಗಲ್ಲ. ಪರಮ ಪದ ಅಂತ ಬರುತ್ತೆ, ಇಲ್ಲಿ ಬರೀ ಪರ ಅಂದ್ರು, ಅಲ್ಲಿ ಪರಮ ಪದ ಬಂದಿದೆ.
इति पृच्छसि देवि नूनमस्मान् इति पृच्छसि देवि नूनमस्मान् इति पृच्छसि देवि नूनमस्मान् मधुरैस्त्वं मणिपादुके निनादैः मधुरैस्त्वं मणिपादुके निनादैः मधुरैस्त्वं मणिपादुके निनादैः वरोधगतस्य रङ्गभर्तुः अवरोधगतस्य रङ्गभर्तुः अवरोधगतस्य रङ्गभर्तुः गतिषु व्यञ्जितरत्नगर्भनाद गतिषु व्यञ्जितरत्नगर्भनाद गतिशो व्यञ्जितरत्नगर्भनाद प्रतिसल्लपसीव पादुके त्वम् प्रतिसल्लवपसीव पादुके त्वम् प्रतिसल्लपस् प्रतिसल्लपसीव पादुके त्वम् प्रतिसल्लपसेव पादुके त्वम् ಇನ್ನೊಂದು ಬೇಕಾದ್ರೆ ನೆಕ್ಸ್ಟ್ ಮಂತ್ ಅಲ್ಲಿ प्रतिसल्लपसीव पादुके त्वम् प्रतिसल्लपसीव पादुके त्वम् प्रतिसल्लप मञ्जुषिञ्जितानाम् कमलानूपुरमञ्जुषिञ्जितानाम् कमलानूपुरमञ्जुषिञ्जितानाम् ನೂಪುರ ಅಂದ್ರೆ ಕಾಲಂದುಗೆ ಕಾಲು ಹಾಕೊಳ್ತಾರಲ್ಲ ಗೆಜ್ಜೆ ಅದು ನೂಪುರ ಮಂಜುಷಿಂಜಿತಾನ ಮುರಬಿಚ್ಚರಣಾರವಿಂದ ರೂಪಂ मुरभिच्चरणारविन्दरूपम् मुरभिच्चरणारविन्दरूपम् ನೋಡಿ ಮುರಭಿತ್ ಚರಣಾರವಿಂದ ಮುರಬಿಚ್ಚರಣಾರವಿಂದ ಮುರಬಿಹಿ ಚರಣಾರವಿಂದ ಆಗಿದ್ರೆ ಮುರಬಿಶ್ಚರಣಾರವಿಂದ ಶ್ಚುತ್ವ ಸಂಧಿ ವ್ಯತ್ಯಾಸಗಳು ಮಹಿತಾನಂದಮವಾಪ್ಯ ಪೂರುಷಾರ್ಥಂ महितानन्दमवाप्य पूरुषार्थम् महितानन्दमवाप्य पूरुषार्थम् अनघैर्मणिपादुके निनादैः अनघैर्मणिपादुके निनादैः अनघैर्मणिपादुके निनादैः अहमन्नाद इतीव गायसि त्वम् अहमन्नाद इतीव गायसि त्वम् मन्नाद इतीव गायसि त्वम् मधुवैरिपदाम्बुजं भजन्ति मधुवैरिपदाम्बुजं भजन्ति मधुवैरिपदाम्बुजं भजन्ति वैरि मणिपादावनि मञ्जुषिञ्जितेन मणिपादावनिमञ्जुषिञ्जितेन मणिपादावनिमञ्जुषिञ्जितेन प्रसीव मुहुः स्वयं प्रजानाम् पठसीव मुहुः स्वयं प्रजानाम् पठसेव मुहुः स्वयं प्रजानाम् अपरोपज्ञमरिष्टशान्तिमन्त्रम् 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 श्रुतिभिः परमं पदं मुरारेः श्रुतिभिः परमं पदं मुरारेः श्रुतिभिः परमं पदं मुरारेः अनिदङ्कारमनेवमित्युपात्तम् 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 इदमित्थमिति ब्रवीषि नूनम् इदमित्थमिति ब्रवीषि नूनम् इदमित्थमिति ब्रवीषि नूनम् मणिपादावनिमञ्जुभिः प्रणादैः मणिपादावनिमञ्जुभिः प्रणादैः मणिपादावनिमञ्जुभिः प्रणादैः मुनयः प्रणिधानसन्निरुद्धे मुनयः प्रणिधानसन्निरुद्धे मुनयः प्रणिधानसन्निरुद्धे हृदिरङ्गेश्वररत्नपादुके त्वाम् रुधिरङ्गेश्वररत्नपादुके त्वाम् हृदिरङ्गेश्वररत्नपादुके त्वाम् विनिवेश्य विभावयन्त्यनन्याः
विनिवेश्य विभावयन्त्यनन्याः विनिवेश्य विभावयन्त्यनन्याः प्रणवस्य प्रणिधिं तव प्रणादम् प्रणवस्य प्रणिधिं तव प्रणादम् प्रणवस्य प्रणिधिं तव प्रणादम् मधुरं मणिपादुके प्रवृत्ते मधुरं मणिपादुके प्रवृत्ते मधुरं मणिपादुके प्रवृत्ते भवती रङ्गपतेर्विहारकाले भवति रङ्गपतेर्विहारकाले भवते रङ्गपतेर्विहारकाले विहाराकाले राक्तल्पुट मण्डिलो अभयार्तनाय समोऽभ्यपेतान् अभयार्थनय नयन नयन अभयार्तनय correct. अभयार्तनय समभ्युपेतान् अभयार्थनय समुभ्युपेतान् अभिसंवादयतीव मञ्जुनादैः अभिसंवादयतीव मञ्जुनादैः अभिसंवादयतीव मञ्जुनादैः तव सोर्मम पारणां दिशन्ति शवसो मम पारणां दिशन्ति शवसो मम पारणां दिशन्ते मणिपादावनि मञ्जुळै प्रणादैः मणिपादावनि मञ्जुळैः प्रणादैः मणिपादावनि मञ्जुळैः प्रणादैः रमया क्षमया च दत्तहस्तम् रमया क्षमया च दत्तहस्तम् रमया क्षमया च दत्तहस्तम् समये रङ्गधुरीणमानयेताः समये रङ्गधुरीणम् आनयेथाः समये रङ्गधुरीणम् आनयेताः अनुयाति नित्यममृतात्मिका कलाम् अनुयाति नित्यममृतात्मिकां कलाम् अनुयाति नित्यममृतात्मिकां कलाम् तव रङ्गचन्द्रमणिपादुझङ्कृतम् तव रङ्गचन्द्रमणिपादुझङ्कृतम् स्वरङ्गचन्द्रमणिपादुझङ्कृतम् स्तवसामुखेन परिभुज्य यत्क्षणात् शवसामुखेन परिभुज्य यत्क्षणात् श्रवसा मुखेन परिभुज्य यत्क्षणात् अजनामरत्वमुपयान्ति उपयान्ति साधवः अजरामरत्वम् उपयान्ति साधवः अजरामरत्वम् उपयान्ति साधवः परुषैरजस्रमसतामनर्थकैः परुषै अजस्रम् परुषैरजस्रम् असतामनर्थकैः करवर्धः परुषैरजस्रम् असतामनर्थकैः परुषैरजस्रम् असतामनर्थकैः परुषैरजस्रम् असतामनर्थकैः परिवारपैशुनविखत्तनादिभिः परिवादपैशुनविकत्थनादिभिः परिवादपैशुनविकत्थनादिभिः मधुकैटभारिमणिपादुके मम मधुकैटभारि मणिपादुके मम मधुकैटभारिमणिपादुके मम श्रुतिदुष्कृतानि विनिवारयस्वनैः श्रुतिदुष्कृतानि विनिवारयस्वनैः श्रुतिदुष्कृतानि विनिवारयस्वनैः पादुके परिजनस्य दूरतः पादुके परिजनस्य दूरतः पादुके परिजनस्य दूरतः सूचयन्ति खलु तावकास्वनाः सूचयन्ति खलु तावकास्वनाः सूचयन्ति खलु तावकास्वनाः लीलया भुजगतल्पमुज्झतः लीलया भुजकतल्पमुञ्झतः मुञ्झतः
लीलया भुजगतल्पमुज्झतः ಉಜ್ಜತ ಅದು ಜಾಮತ್ತು ಉಜ್ಜ ಮಹಾಪ್ರಾಣ लीलया भुजगतल्पमुच्यतः ಹೌದು ಶ್ರೀಮತಸ್ತ್ರಿ ಚತುರಾನ್ ಪದಕ್ರಮಾನ್ श्रीमधत्रिचतुरान् पदक्रमान् श्रीमतस्त्रिचतुरान् पदक्रमान् ದೇವಿ ದೈತ್ಯ ದಮನಾಯ ಸತ್ವರಂ देवि दैत्यदमनाय सत्वरम् देवि दैत्यदमनाय सत्वरम् ಪ್ರಸ್ಥಿತಸ್ಯ ಮಣಿಪಾದುಕೆ ಪ್ರಭೋಃ प्रस्थितस्य मणिपादुके प्रभोः प्रस्थितस्य मणिपादुके प्रभोः ವಿಶ್ವಮಂಗಲ ವಿಶೇಷ ಸೂಚಕಂ विश्वमङ्गलविशेषसूचकम् विश्वमङ्गलविशेषसूचकम् ಶಾಕುನಂ ಭವತಿ ತಾವಕಂ ಋತಂ शाकुनं भवति तावकं वृतम् शाकुनं भवति तावकमृतम् ದಾತುಮರ್ಹಸಿ ತದಾ ಮಮ ಶ್ರುತೌ दातुमर्हसि तदा मम श्रुतौ दातुमर्हसि तदा मम श्रुतौ ದೇವಿ ರಂಗಪತಿ ರತ್ನ ಪಾದುಕೆ देवि रङ्गपति रत्नपादुके देवि रङ्गपतिरत्नपादुके ಉತ್ಪಲಸ್ಯ ಭವದೀಯ ಶಿಂಜಿತಂ विह्वलस्य भवदीयसिञ्चितम् विह्वलस्य भवदीयशिञ्जितम् ಮಧುಕರ್ಣರಸನಾರಸಾಯನಂ स्वादुकर्णरसनारसायनम् स्वादुकर्णरसनारसायनम् ಅಹಮುಪರಿ ಸಮಸ್ತ ದೇವತಾನಾಂ अहमुपरि समस्तदेवतानाम् उपरि समस्तदेवतानाम् उपरि ममैष विभाति वासुदेवः उपरि ममैष विभाति वासुदेवः विभाति ಸೇರಿಸ್ಕೋಬೇಕು ಹೌದು उपरि ममैष विभाति वासुदेवः ದಿಹ ಪರತರಂ ನ ಕಿಂಚಿದಸ್ಮಾತ್ तदिह परतरं न किञ्चिदस्मात् तदिह परतरं न किञ्चिदस्मात् इति वदसीव पदावनि प्रणादैः इति वदसीव पदावनि प्रणादैः इति वदसेव पदावनि प्रणादैः अवनत विबुधेन्द्रमौलिमाला अवनत विबुधेन्द्रमौलिमाला अवनत विबुधेन्द्रमौलिमाला मधुमद शिक्षित मंथर प्रयाता मधुमदशिक्षितमन्थरप्रयाता मधुमदशिक्षितमन्थरप्रयाता प्रथयसि परिरब्ध शौरिपादा प्रतयसि परिरब्धशौरिपादा सीमकम् प्रथयसि परिरब्धशौरिपादा मन कलहेन वियात जल्पितानि मणिकलहेन वियात जल्पितानि मणिकलहेन वियातजल्पितानि आस्थानेषु त्रिदश महितान् वर्तयित्वा विहारान् आस्थानेषु त्रिदशमहितान् वर्तयित्वा विहारान् स्थानेषु त्रिदशमहितान् वर्तयित्वा विहारान् स्थाने स्थाने निज परिजनं वारयित्वा यथार्थम् स्थाने स्थाने निजपरिजनं वारयित्वा यथार्हम् स्थाने स्थाने निजपरिजनं वारयित्वा यथार्हम् असागारं स्वयमुपसरन् पादुके मञ्जुनादा वासागारं स्वयमुपसरन् पादुके मञ्जुनाथाम् वासागारं स्वयमुपसरन् पादुके मञ्जुनादाम् आपर्यङ्कात् न खलु भवतीं रङ्गनाथो जहाति आपर्यङ्कात् न खलु भवतीं रङ्गनाथो जहाति आपर्यङ्कात् न खलु भवतीं रङ्गनाथो जहाति
रङ्गनाथो जहाति अन्तर्न्यस्तैः अन्तर्न्यस्तैः అంతర్న్యస్తైః अन्तर्न्यस्तैर्मणिभिरुदितं पादुके रङ्गबन्धौ अंतर्न्यस्थैर्मणिभिरुदितं पादुके रङ्गबन्धौ అంతర్న్యస్తైర్మణిభిరుదితం పాదుకే రంగబంధౌ मन्दं मन्दं निहितचरणे मञ्जुळं ते निनादम् मन्दं मन्दं निहितचरणे मञ्जुलं ते निनादम् మందం మందం నిహితచరణే మంజుళం తే నినాదం पश्यन्त्यादिक्रमपरिणते प्राक्तनीं तां परायाः पश्यन्त्यादिक्रमपरिणते प्राक्तनीं तां परायाः పశ్యంత్యాధిక్రమణ పరిణితేర్ప్రాక్తనేం తాం పరాయాః मन्ये मित्रावरुणविषयादुच्चरन्तीमवस्थाम् मन्ये मित्रावरुणविषयाधुच्चरन्तीम् अवस्थाम् మన్యే మిత్రావరుణ విషయాదుచ్చరంతేం అవస్థాం 400 ಶ್ಲೋಕಗಳಾಯಿತು ಜಾಗದಲ್ಲಿ ನಿಲ್ಲಿಸೋಣ ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನೇ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರವೇ ನಮಃ ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ ಸರ್ವಂ ಶ್ರೀ ವಾಸುದೇವಾರ್ಪಣಮಸ್ತು